ओम मुनित्रयं नमस्कृत्य लोकैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षड्विंशः पाठः गतपाठः सम्पन्नः। तस्मिन् षड्विंशे पाठे वयं तावत् सर्वादीनि सर्वनामानि इति सूत्रम् आदाय विमर्शं कृतवन्तः। तत्सूत्रगतश्च विमर्शः अस्माभिः क्रियमाण एव च वर्तते। तत्र विशिष्य एतावता आदौ तु सूत्रार्थः ज्ञातः। नाम सर्वादिगणे पठितानि यानि शब्दस्वरूपाणि आहत्य 35 तेषां सर्वनामसंज्ञा भवति। सर्वेषां नामानि सर्वनामानि। सर्व आदिः यस्य समुदायस्य, यस्य शब्दसमुदायस्य तद्गतसमुदाये विद्यमानानि शब्दस्वरूपाणि सर्वादीनि भवन्ति इति तत्र बहुव्रीहिसमासः उक्तः। किञ्च बहुव्रीहि समासे अत्र पूर्वपक्षः अस्माभिः आदौ स्वीकृतः यत् बहुव्रीहिसमासस्तु अन्यपदार्थप्रधानः। तत्र अन्यपदार्थे समस्यमानपदार्थानां परिगणनम् अर्थग्रहणं वा न भवति। अतः सर्वशब्दस्तु समस्यमानपदेषु अन्यतमः, समस्यमानपदयोः अन्यतमः इति कृत्वा अन्यपदार्थत्वेन सर्वशब्दस्य परिगणनं न स्यात्। तस्मात् तत्र 34 शब्दानामेव सर्वनामसंज्ञा स्यात्। सर्वादिगणे पठितस्य प्रथमस्य सर्वशब्दस्य तु सर्वनामसंज्ञा न स्यात्। तथा चेत् सर्वनामसंज्ञां निमित्तीकृत्य कार्याणि अपि सर्वशब्दान् न प्रवर्तेरन्, अनिष्टानि च रूपाणि लभ्येरन्। तन्माभूत् इति हेतोः सर्वशब्दस्यापि सर्वनामसंज्ञा वक्तव्या। तर्हि उत्थितस्य पूर्वपक्षस्य कथं तत्र निरासः इति चेत् तत्र उक्तं भोः बहुव्रीहेः प्रकारद्वयं। तद्गुणसंविज्ञानो बहुव्रीहिः, अतद्गुणसंविज्ञानो बहुव्रीहिः। तस्य सामान्येन अर्थः च श्रुतः अस्माभिः यत् समस्यमानपदेषु कस्यचित् अन्यपदार्थे अन्तर्भावः यस्मिन् बहुव्रीहौ भवति सः बहुव्रीहिः, तद्गुणसंविज्ञानो बहुव्रीहिः। समस्यमानपदयोः अर्थस्य अन्तर्भावः अन्यपदार्थे न भवति यस्मिन् बहुव्रीहौ सः बहुव्रीहिः, अतद्गुणसंविज्ञानो बहुव्रीहिः। तद्गुणसंविज्ञानबहुव्रीहेः उदाहरणं तु सर्वादीनि इत्येव। अतद्गुणसंविज्ञानो संविज्ञानस्य बहुव्रीहेः उदाहरणं तु चित्रगुरित्यादिः अग्रे वक्ष्यते व्याख्यात्रमूले एव। तत्र च एतं बहुव्रीहेः प्रकारम् अथवा एतत् प्रकारद्वयं
पोषयितुं तत्र आनर्थक्यात् तदङ्गेषु इति मीमांसाशास्त्रगतं सूत्रमपि व्याख्यात्र अत्र ईषत् चर्चितं। तदपि अस्माभिः निदर्शनत्वेन यथा बुद्धिः यथा सामर्थ्यं च तस्यापि समन्वयनं कृतं। ततः च तत्र सूत्रकारः एव बहुव्रीहेः एतादृशभेदद्वयस्य कल्पने प्रमाणं भवति। तत्र हलिसर्वेषाम् इति सूत्रे अथवा अधः सर्वेषाम् इति अन्यदपि सूत्रं वर्तते। एतादृशेषु सूत्रेषु सर्वेषाम् इत्यादि प्रयोगद्वारा सूत्रकारस्यापि इदम् अभिमतं वर्तते यत् सर्वशब्दस्य सर्वनामसंज्ञा भवतु। तच्च तद्गुणसंविज्ञानो बहुव्रीहिः इति पक्षस्वीकारे एव सम्भवेत्। इति पक्षस्वीकारस्यापि स्वीकारे सत्यपि दत्तमः सः पक्षोऽपि स्वीकर्तव्यः। तदा सर्वशब्दस्यापि सर्वनामसंज्ञा भवति। अन्यथा सर्वेषाम् इति प्रयोगमेव न कुर्यात् सूत्रकारः। यतोहि सर्वेषाम् इति प्रयोगे सुडागमः सर्वनामसंज्ञां निमित्तीकृत्य उत्पन्नः वर्तते अथवा आगतः वर्तते। यदि सर्वशब्दस्य सर्वनामसंज्ञैव नाभीष्टा भविष्यत् तर्हि सर्वाणाम् इति किमपि वदेत् रामाणाम् इतिवत्। परन्तु तथा सूत्रकारेण न प्रयुक्तं, सर्वेषाम् इत्येव प्रयुक्तम्। अतः सूत्रकारस्य अयं प्रयोगः तत्र ज्ञापकः भवति। तद्गुणसंविज्ञानबहुव्रीहेः पोषणाय, नाम तस्य सिद्धान्तस्य ज्ञापनाय वा। समीचीनम्। एतावान् विचारः कश्चन अस्माभिः कृतः। तत्र च तद्गुणसंविज्ञानो बहुव्रीहिः इत्यस्य कथं विग्रहः तद् व्याख्यातुः शब्दैरपि अस्माभिः दृश्यमानः वर्तते। गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तिः इत्थम् आसीत्। तथा च सर्वादीनि तद्गुणसंविज्ञानो बहुव्रीहिः तस्य अन्यपदार्थस्य गुणाः विशेषणानि वर्तिपदार्थरूपाणि तेषां संविज्ञानम् इत्यादि। एवं खलु। इतः अग्रे अधुना पठनीयं वर्तते। विग्रहम् एकवारं पुनः वयं श्रुत्वा अग्रे सरामः। तत्र एवञ्च अधुना अजन्तपुल्लिङ्गप्रकरणस्य अस्य 27 एष पाठः भवति तत्र आरब्धः। आम्, तर्हि पुनः विग्रहम् अनुसरामः। तद्गुणसंविज्ञानः बहुव्रीहिः इत्यस्य किमुक्तवान्? तस्य नाम अन्यपदार्थस्य गुणाः अर्थात् विशेषणानि अर्थात् वर्तिपदार्थरूपाणि। इतोपि सरलतया कथयामि, यदि समस्यमानपदानि ययोः मध्ये मिथः समासः जायमानः भवति, तेषां संविज्ञानम् अर्थात् क्रियान्वयितयाद् विज्ञानम्। एवं खलु। क्रियान्वयनं किं वर्तते? सर्वनामसंज्ञायाः प्रवृत्तिः प्रकृते। एवमेव तत्तत् स्थाने भिन्नभिन्नक्रियान्वयनं बोध्यम्। नाम सर्वनामसंज्ञायाः प्रवृत्तौ अन्तर्भावः सर्वशब्दस्यापि अथवा समासवर्तिपदार्थस्य पदस्यापि।
विज्ञानं यत्र तद् यत्र सः तद्गुणसंविज्ञानः इति व्युत्पत्तिः। नाम एवं रीत्या तद्गुणसंविज्ञानो बहुव्रीहि इत्यस्य व्युत्पत्तिः उच्यते। एवं खलु। आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इति तिङन्तेषु एकं सूत्रं पठिष्यते। तत्रापि मूलेव अयं न्यायः ग्रन्थकारेण वक्ष्यते। आम् प्रत्ययवत् आम् प्रत्ययः इत्यत्र तद्गुणसंविज्ञानो बहुव्रीहिः इत्यत्र वक्ष्यते। अतः अधुना अस्मिन् विषये यदि स्पष्टता कृता तर्हि अग्रिमेषु प्रकरणेषु कदाचित् तत् प्रयोजनाय भवति इति। सम्यक्। इदानीम् अन्यान् अपि कांश्चन विचारान् विशिष्टान् अग्रे कथयन् अस्ति ग्रन्थकारः। कथयति यत्र संयोगसमवायान्यतरसम्बन्धेन अन्यपदार्थे वर्तिपदार्थान्वयः तत्र प्रायेण तद्गुणसंविज्ञानो बहुव्रीहिः इति कथयति। इति नाम इतोपि स्पष्टीकुर्वन् कथयति। भवन्तः न्यायशास्त्रम् अथवा तस्य आधारभूतमपि ज्ञानं यदि वहन्ति तर्हि अस्याः पङ्क्तेः अवगमनाय इतोपि सारल्यं भवेत्। कथयति यत्र संयोगसमवाय अन्यतरसम्बन्धेन एवं खलु। नाम संयोगसमवायाख्यान्यतरसम्बन्धेन अन्यपदार्थे वर्तिपदार्थान्वयः। अन्यपदार्थे वर्तिपदार्थस्य अन्वयो भवति। प्रकृते यथा अन्यपदार्थः कः? शब्दस्वरूपाणि। तेषु शब्दस्वरूपेषु सर्वशब्दः अपि वर्तते समवायसम्बन्धेन। यथा तन्तौ पटः भवति एवं खलु वदन्ति। अधिकास्तु नैयायिकाः एव अत्र स्पष्टीकर्तुं शक्नुवन्ति। तथापि यथामति मया यत्नः क्रियते। यथा तन्तौ पटः क्षन्तव्यः पटे तन्तुः भवति। पटे तन्तुः न तु तन्तौ पटः एवं खलु। पटः नाम वस्त्रं। तर्हि अत्र यत्र संयोगसमवायान्यतरसम्बन्धेन तर्हि अन्यतरशब्देन किं ज्ञाप्यते? संयोगसम्बन्धेन वा अथवा समवायसम्बन्धेन वा? अन्यपदार्थे वर्तिपदार्थान्वयः। नाम अन्यस्मिन् पदार्थे वर्तिपदार्थस्य सम्बन्धः यत्र भवति अन्यपदार्थे सः विद्यमानः स्यात्। तद्विद्यमानं स्यात् किं? वर्तिपदार्थं। वर्तिपदार्थम् अर्थात् समस्यमानपदार्थं। तत्र प्रायेण तद्गुणसंविज्ञानो बहुव्रीहिः भवति इति। नाम सर्वादीनि इति तत्र तद्गुणसंविज्ञानो बहुव्रीहिः इत्येव खलु अस्माभिः प्रतिपादितं वर्तते। तथापि प्रायेण इति कथयति। प्रायेण इति उक्त्वा उदाहरणमपि प्रस्तौति। उदाहरणं पश्यन्तु किं कथयति। यथा द्विवासा देवदत्तो भुङ्क्ते लम्बकर्णं भोजयेत् इत्यादौ। एवं खलु। द्वौ वाससी यस्य सः द्विवासा। वाससी इति कुतः प्रयुक्तं? वासस् इति शब्दः नपुंसकलिङ्गे भवति वस्त्रार्थे पटार्थे। वासो द्वयमेव धरति यः। द्वे वाससी यस्य सः कः? सः देवदत्तः। लम्बकर्णं भोजयेत्। लम्बौ कर्णौ यस्य सः लम्बकर्णौ। एवं खलु। तर्हि उदाहरणद्वये अपि पश्यन्तु। द्विवासा इत्यत्र वर्तिपदार्थद्वयं वर्तिपदं किं? द्वि इति एकं पदम् अपि च वासस् इति पदम्।
तर्हि तत्र वासः यद्वर्तते, नाम वस्त्रं यद्वर्तते, तद् संयोगसमवायान्यतरसम्बन्धेन अस्मिन् देवदत्ते वर्तते खलु। देवदत्ते तद्वासः अस्ति खलु, तद्वस्त्रम् अस्ति खलु, एवं खलु। अपि च लम्बकर्णं भोजयेत्, द्विवासा देवदत्तः भुङ्क्ते इत्यत्र संयोगसम्बन्धेन वस्त्रं वर्तते, लम्बकर्णं भोजयति इत्यत्र समवायसम्बन्धेन कर्णौ तस्मिन्नेव वर्तेते। तथापि प्राधान्येन इह वाससः एव केवलस्य अर्थबोधः अथवा कर्णयोः एव केवलयोः अर्थबोधः न भवति खलु। यः देवदत्तः अस्ति तस्य यः च लम्बकर्णः वर्तते तस्य बोधः भवति। अतः प्रकृते संयोगसमवायान्यतरसम्बन्धेन अन्यपदार्थे, नाम देवदत्तादौ अन्यपदार्थे वर्तिपदार्थस्य अन्वयः नाम सम्बन्धो भवति इति। अतः एतादृशस्थाने तद्गुणसंविज्ञानो बहुव्रीहिर्भवति इति उच्यते। कथयति तत्र हि वाससः करणयोश्च भुजिक्रियान्वयाभावे अपि, एवं खलु, भोजयेत् भुजिक्रिया वर्तते। तर्हि भोजनक्रियायाम् अन्वयस्य नाम सम्बन्धस्य अभावे अपि सन्निहितत्वमात्रेण तद्गुणसंविज्ञानत्वम्, एवं खलु। यद्यपि तद् पूर्वं लक्षणं किमुक्तं, नाम तेषां संविज्ञानं क्रियान्वयितया विज्ञानम्, एवं खलु। क्रियान्वयितया अपि विज्ञानं भवेत्, नाम क्रियायाम् अन्वयोऽपि स्यात् इति। परन्तु प्रकृतस्थले क्रियायाम् अनयोः तु अन्वयः नास्ति, नाम सम्बन्धो नास्ति। भोजयेत् नाम इत्यादि वाक्येषु द्विवासा देवदत्तः भुङ्क्ते इत्यत्र भोजनक्रिया, लम्बकर्णं भोजयेत् इत्यत्र च भोजनक्रिया। तथापि किं कथ्यते, तथापि सन्निहितत्वमात्रेण तद्गुणसंविज्ञानत्वं, सन्निहितत्वं वर्तते संयोगसम्बन्धेन समवायसम्बन्धेन च, एवं खलु। प्रकृते च, प्रकृते कथयति, सर्वशब्दविषये कथयति, कथयति प्रकृते च समुदाये अन्यपदार्थे, एवं खलु। समुदायः 35 शब्दानां यः समुदायः सः अन्यपदार्थभूतः, एवं खलु। सर्वशब्दस्य समवायान्तर्गत आरोपित अवयविभावसम्बन्धसत्वात् तद्गुणसंविज्ञानत्वम्, एवं खलु। नाम समवायान्तर्गतः यः भवति अवयवावयविभावसम्बन्धः सः आरोप्यते अत्र। समुदायः अवयवी, तस्य एकः अवयवः सर्व इति शब्दः। अतः समवायसम्बन्धसत्वात्, नाम एतादृशसमवायसम्बन्धः अत्र वर्तते, संविज्ञानत्वम् अत्र बोध्यम् इति। नाम अत्र साक्षात् तत्र पटे यथा तन्तुः भवति अथवा अवयवावयविभावसम्बन्धः यथा भवति, तथा कदाचित् तथा सर्वशब्दः कस्य अवयवः इति साक्षात् यथा स्थूलेषु पदार्थेषु दृश्यते तथा अत्र न दृश्येत, परन्तु तादृशः सम्बन्धः अत्र आरोप्यते। समुदायः अत्र अवयवी भवति, सर्व इति तु अवयवः भवति। अतः एतादृश अवयवावयविनोः तत्र स्वीकारेण समवायसम्बन्धारोपद्वारा प्रकृते तद्गुणसंविज्ञानं बहुव्रीहिः निर्वाह्यते। अग्रे कथयति स्वस्वामिभावात् सम्बन्धेन अन्यपदार्थे वर्तिपदार्थान्वये तु
किं किं पुनः पठामि, स्वस्वामिभावादिसम्बन्धेन यत्र अवयवावयविभावसम्बन्धो न भवति, परन्तु स्वस्वामिभावादिसम्बन्धः यत्र भवति, तादृशसम्बन्धेन अन्यपदार्थे वर्तिपदार्थान्वये, नाम तादृशसम्बन्धं पुरस्कृत्य अन्यस्मिन् पदार्थे वर्तिपदार्थस्य अन्वयः नाम सम्बन्धः यदि भवति, वर्तिपदार्थः नाम समस्यमानपदस्य अर्थस्य, समस्यमानपदस्य यः अर्थः तस्य अर्थस्य अन्वयः नाम सम्बन्धः यदि भवति, सम्बन्धे तु अतदुगुणसंविज्ञानो बहुव्रीहिः, नाम उक्तप्रकारेण यः प्रकारः अधुना उक्तः संयोगसमवायात् सम्बन्धेन यत्र वर्तिपदार्थः अन्यपदार्थे अन्वेति तत्रैव तदुगुणसंविज्ञानो बहुव्रीहिः भवति। यत्र वर्तिपदार्थः अन्यपदार्थे नान्वेति तत्र तु अतदुगुणसंविज्ञानो बहुव्रीहिः भवति। उदाहरति च किं, यथा चित्रगुम् आनय इत्यादौ इत्यलं। चित्रगुः इत्यत्र पूर्वमपि मया ईषत् उक्तमासीत्, अधुनापि व्याख्यात्रा अधुना उच्यमानं वर्तते। कथं विग्रहः? चित्राः नाम चित्रवर्णयुक्ताः गावः यस्य सः चित्रगुः। चित्रगुः कः? कश्चन देवदत्तः, गोपः वा, एवं खलु? तर्हि वर्तिपदार्थभूते पदे के, अथवा वर्तिपद समस्यमानपदे के इति चित्र गो। अनयोः द्वयोः अन्यपदार्थे सम्बन्धः वर्तते, अन्वयः वर्तते, परन्तु स्वस्वामिभावात् सम्बन्धं पुरस्कृत्य सम्बन्धः वर्तते, अन्वयः वर्तते, न तु अवयवावयविभावसम्बन्धं पुरस्कृत्य तत्र अन्यपदार्थे प्रवेशः अस्ति। यथा द्विवासा, लम्बकर्णः अथवा सर्वादीनि इति, एवं खलु? चित्राः सन्ति ये गावः, तेषाम् अवयवावयविभावत्वेन सम्बन्धः गोपेन अथवा यः चित्रगुः अस्ति तेन सह सुतरां नास्ति, न भवितुम् अर्हत्येव। अतः अथवा सरलतया कथनीयं चेत् तर्हि तत्र वर्तिपदार्थाः ये वर्तन्ते अथवा समस्यमाने यानि पदानि वर्तन्ते तेषाम् अर्थस्य समावेशः अन्यपदार्थे नास्ति इति कृत्वा अतदगुणसंविज्ञानो बहुव्रीहिः तत्र भवति इति। सम्यक् इति अस्ति अत्र कश्चन विशेषः। एवं किल? तर्हि अस्य विग्रहविषये यावच्छक्यम् अस्माभिः अत्रैव पूर्णतया स्पष्टतार्थं यत्नः यदि क्रियेत तर्हि नूनम् अग्रिमप्रकरणेषु तदिदं लाभाय स्यात्, सौकर्याय स्यात्। अस्तु, इदानीम् अग्रे कांश्चन विशिष्टान् विचारान् कथयन्नस्ति, मूलसम्बद्धान्। यद्यपि विग्रहविचारः मूले नोक्तः तथापि अपेक्षितः इति कृत्वा निश्चयेन तत्र चिन्तनं कर्तव्यं। भवतु, अग्रे कथयति, ननु सर्वविश्व इत्येवं सर्वादिशब्दानां केवलानामेव सर्वादिगणे पाठात् परमसर्वादिशब्दानां कथं सर्वनामता इत्यत आह। अवतरणिका आदौ अवगन्तव्या, नाम कः पक्षः अथवा कः विचारः आरभ्यमाणः वर्तते, किम् आक्षिपन्नस्ति पूर्वपक्षी, तदवगन्तव्यं। तच्च अवतरणिकायां भवति। पुनः पश्यन्तु, सर्वविश्व इत्येवं सर्वादिशब्दानां केवलानामेव सर्वादिगणे पाठात्, नाम सर्व विश्व उभय एतादृशाः एव खलु गणे पठिताः वर्तन्ते शब्दाः।
कथयति परमसर्वादिशब्दानां परमश्च असौ सर्वश्च परमसर्वा एवं खलु इत्यपि शब्दः श्रूयेत। नाम सर्वशब्दस्य कृते परम इति विशेषणं प्रदाय केनचित् उपयुज्येत किं परमसर्व। तर्हि परमसर्व इति सर्वान्तशब्दः, अर्थात् सर्वनामान्तशब्दः। सर्वनामशब्दः अस्य शब्दस्य अन्ते वर्तते, समस्तशब्दस्य अन्ते वर्तते, अतः परमसर्व इति सर्वनामसंज्ञां भजते। एवं खलु। तर्हि प्रकृते सर्व इति शब्दः अन्ते वर्तते, अतः सर्वान्तस्यापि सर्वनामसंज्ञा न खलु स्यात्, अपेक्षिता अस्ति। सर्वादिगणे पठिताः शब्दाः येषां शब्दानाम् अन्ते वर्तन्ते तेषामपि सर्वनामसंज्ञा अपेक्षिता वर्तते। क्वचिन्नापेक्षिता वर्तते। यत्र नापेक्षिता वर्तते तत्र अग्रे निषेधः वक्ष्यते। एवं खलु। तर्हि नाम परमसर्व इत्यादयः सर्वनामान्ताः शब्दाः तु गणेन पठिताः, तत्र तु केवलाः सर्व विश्व इत्येते एव पठिताः। तर्हि तेषां सर्वनामता कथं स्यात् इत्यत आह। अतः तत्र कथयति, समाधानं कथयति। पश्यन्तु, मूलं किं कथयति, तदन्तस्यापीति इति तत्र उच्यते। मूले पश्यन्तु, तदन्तस्यापीयं संज्ञा। भोः, एषा संज्ञा तदन्तस्यापि वर्तते। यद्यपि इयं संज्ञा पदाधिकारेण पठिता, अङ्गाधिकारेण पठिता, येन तत्र पदाङ्गाधिकारे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् इत्यस्याः परिभाषायाः प्रवृत्तिः स्यात्। एवं खलु। पदाधिकारे अङ्गाधिकारे च तत्र नियमः पठिष्यते। यद्यपि पूर्वं श्रुतः स्यात् सः नियमः, अग्रे पठिष्यते। अङ्गाधिकारः च पूर्वम् अङ्गस्य इति सूत्रं पठित्वा अस्माभिः ज्ञातः। पदाधिकारः अग्रे ज्ञास्यते। पदाधिकारे यानि कार्याणि उक्तानि तानि तदन्तस्यापि भवन्ति इति। तर्हि प्रकृते किमुच्यते, नाम प्रकृते पदाधिकारे अथवा अङ्गाधिकारे सर्वनामसंज्ञा नास्ति खलु, सर्वनामसंज्ञायाः विधानं नास्ति खलु। अतः किं, सर्वादिगणपठिताः शब्दाः येषां शब्दानाम् अन्ते वर्तन्ते तदन्तानामपि ग्रहणं सर्वनामसंज्ञार्थं सर्वनामसंज्ञाकोटौ कार्यं वा इति जिज्ञासा भवति। तर्हि तत्र समाधानम् उक्तमेव, किं, तदन्तस्यापीयं संज्ञा, सः अन्ते यस्य अथवा तत् अन्ते यस्य सः तदन्तः, तस्य तदन्तस्य, नाम सर्वादिशब्दः यस्य अन्ते वर्तते तादृश सर्वान्तस्य अथवा सर्वाद्यन्तस्यापि प्रकृते ग्रहणं भवत्येव इत्युच्यते। एवं खलु। तर्हि अत्र जिज्ञासा जायते, भोः, कथं भवता इदमुच्यते? नाम सर्वादिगणे पठिताः शब्दाः येषाम् अन्ते भवन्ति तेषाम् अपि तत्र सर्वनामसंज्ञा भवितुम् अर्हति इति। किम् एतद् तदन्तस्यापीयं संज्ञा इति किं मुनित्रयस्य वचनम् अस्ति वा, सूत्रकारेण तथा उक्तं वा, वार्तिककारेण तथा उक्तं वा, अथवा भाष्यवचनमिदमस्ति वा? अत्र प्रमाणं किम् अस्ति तदुच्यते अग्रे। व्याख्याता कथयति, द्वन्द्वे चेति इति।
मूले पश्यन्तु, द्वन्द्वे च इति ज्ञापकात्। भोः प्रमाणमस्ति, अत एव खलु उच्यते, अन्यथा कथं? मुनित्रयं नमस्कृत्य एव खलु एषः ग्रन्थः मया निर्मितो वर्तते, तेषाम् उक्तीः सम्यक्तया दृष्ट्वा, वा न वा? तर्हि तत्र द्वन्द्वे च इति सूत्रम् अग्रे अस्माभिः पठिष्यते। तस्य सूत्रस्य कः अर्थः इति चेत्, द्वन्द्वे सर्वनामसंज्ञायाः निषेधः वक्तव्यः इति तस्य अर्थः। वर्णाश्रमेतराणाम् इत्यादीनि अग्रे उदाहरणानि द्रक्ष्यन्ते। एवं खलु द्वन्द्वे समासे सर्वादिगणे पठिताः ये शब्दाः तेषां सर्वनामसंज्ञा न भवति, एवं किल? तर्हि तदेव कथयति अग्रे, द्वन्द्वे च इत्यनेन सर्वादिशब्दान्तद्वन्द्वस्य, नाम तादृशद्वन्द्वः यस्य अन्ते सर्वादिगणपठितः शब्दः भवति, तादृशस्य सर्वनामसंज्ञा प्रतिषिध्यते। क्व? वर्णाश्रमेतराणाम् इत्यादौ इति। एतं प्रयोगं किञ्चित् सामान्येन पश्यन्तु। वर्णाश्रमेतराणाम् इत्यत्र द्वन्द्वः वर्तते। वर्णाश्च आश्रमाश्च इतरे च एवं विग्रहः भवति, एवं खलु? अलौकिकविग्रहवेलायां समासः क्रियते, अर्थात् वर्णजस् आश्रमजस् इतरजस्, एवं खलु? तर्हि अत्र वयं पश्यन्तु, अस्य नाम अत्र द्वन्द्वः वर्तते, अस्य द्वन्द्वस्य अन्ते सर्वनामसंज्ञकः शब्दः वर्तते। कः? इतर इति अस्ति खलु? तत्र यदि अस्मिन् द्वन्द्वे, कीदृशे द्वन्द्वे? सर्वनामान्ते द्वन्द्वे, नाम सर्वनाम अन्ते अस्ति यस्य, सर्वनामसंज्ञायाः यदि प्राप्तिरेव न स्यात्, कश्चन एवं वदेत्, भोः इतरशब्दः सर्वादिगणे पठ्यते, परन्तु वर्णाश्रमेतर इति शब्दस्तु सर्वादिगणे न पठ्यते, अतः वर्णाश्रमेतर इति शब्दस्य तु सर्वनामसंज्ञा न प्राप्नोति इति चेत्, यदि अत्र सर्वनामसंज्ञा एव न प्राप्ता स्यात्, तर्हि द्वन्द्वे च इति निषेधस्य किं प्रयोजनं? वा न वा? द्वन्द्वसमासे सर्वनामसंज्ञायाः निषेधस्य किं प्रयोजनं? तदेव अग्रे कथयति, यदि केवलानां सर्वादिगणपठितानां सर्वनामता तदा न तु तदन्तानामपि, तर्हि प्रतिषेधो व्यर्थः खलु स्यात्, वा न वा? कथयति, अतः तदन्तस्यापि इयं संज्ञा इति विज्ञायते इत्यर्थः। अतः एतेन ज्ञायते यत् तदन्तस्यापि एषा संज्ञा अभीप्सिता वर्तते सूत्रकारस्य, एवं किल? अन्यथा निषेधमेव न आरभेत, परन्तु निषेधः उक्तः, तर्हि तस्य कः अर्थः? नाम निश्चयेन तदन्तस्यापि सर्वनामसंज्ञा भवति, सर्वत्र न भवति, सः विषयः भिन्नः, यत्र न भवति ते निषेधः तु अग्रे वक्ष्यन्ते, न बहुव्रीहौ द्वन्द्वे च इत्यादयः निषेधः अग्रे वक्ष्यन्ते, तान् वयम् अग्रे पठिष्यामः, एवं किल? अतः प्रकृते
तत्र तदन्तस्यापि एषा संज्ञा परमसर्व इत्यादीनां शब्दानाम् एषा संज्ञा भवत्येव। अतः चतुर्थी एकवचने परमसर्वस्मै, सप्तमी एकवचने परमसर्वस्मिन् इत्यादयः, परमसर्वेषां षष्ठी बहुवचने इत्यादयः प्रयोगाः सर्वनामसंज्ञाकार्ययुक्ताः व्यवहर्तव्याः। यत्र निषेधः तत्र तु न व्यवहर्तव्यम्। एवं खलु। तर्हि अग्रे कथयति, ननु परमसर्वादिशब्देषु गणपठितानां केवलानामेव सर्वादिशब्दानाम् अस्तु सर्वनामता किं कथयति पश्यन्तु अवधानेन। परमसर्वादिशब्देषु गणपठितानां केवलानामेव सर्वादिशब्दानाम् अस्तु सर्वनामसंज्ञा, मास्तु तदन्तानामपि। एवं खलु। न परमसर्व इति शब्दः साध्यते। परमसर्व इत्यस्मिन् शब्दे यः सर्वशब्दः दृश्यते, उत्तरपदत्वेन सर्वशब्दः खलु दृश्यते। कथयति, शब्देषु गणपठितानां केवलानामेव सर्वादिशब्दानां, नाम परमसर्व इत्यत्र उत्तरपदत्वेन श्रूयते यः सर्वशब्दः, तस्य एव केवलस्य सर्वशब्दस्य सर्वनामसंज्ञा भवतु, मास्तु तदन्तानामपि। नाम परमसर्व इति एतावतः समुदायस्य सर्वनामसंज्ञा कुतः वक्तव्या? मास्तु परमसर्व इत्यस्मिन् शब्दे यः सर्वशब्दः वर्तते, उत्तरपदत्वेन यः श्रूयमाणः वर्तते, समासस्य उत्तरपदत्वेन यः दृश्यमानः वर्तते, तस्य एव सर्वनामसंज्ञा भवतु। एवं च अन्यत्र एवमेव अन्यत्रापि अवगन्तव्यम्। कथयति, सर्वनाम्नः स्मै इत्यादि सर्वनामकार्याणाम् अङ्गाधिकारस्थत्वेन, नाम चतुर्थी विभक्तेः एकवचने सर्वनाम्नः स्मै इति उच्यते। नाम सर्वनामसंज्ञकात् अदन्तात् परतः विद्यमानस्य ज्ञे इत्यस्य स्मै इति आदेशो भवति इति तस्य अर्थः। तच्च सूत्रम् अङ्गाधिकारे पठितं वर्तते। एवं खलु। कथयति तदेव, सर्वनाम्नः स्मै इत्यादि सर्वनामकार्याणाम् अङ्गाधिकारस्थत्वेन, कथयति अग्रे, पदाङ्ग अधिकारे तस्य च तदन्तस्य च। अधुनैव मया पूर्वमपि एषा परिभाषा उक्ता आसीत्। पदाङ्गाधिकारे तस्य च तदन्तस्य च इति परिभाषया, एवं खलु। नाम सर्वनामसंज्ञा पदाङ्गाधिकारे न पठिता स्यात्, परन्तु सर्वनाम संज्ञासम्बद्धानि बहूनि कार्याणि पदाङ्गाधिकारे पठितानि सन्ति खलु। तेषु कार्येषु सर्वनाम्नः स्मै इत्यपि एकम् अन्यतमं कार्यं भवति खलु। अतः सर्वान्तस्य ग्रहणं भविष्यत्येव खलु। स्मै इत्यादीनि कार्याणि कर्तुं पदाङ्गाधिकारे तस्य च तदन्तस्य च। अतः समग्रस्यापि तदन्तस्य सर्वनामसंज्ञा वक्तव्या इति न स्यात् खलु। तस्मिन् विद्यमानस्य एकदेशस्य, नाम परमसर्व इति अन्ते यः सर्वः वर्तते, तस्यैव सर्वनामसंज्ञा उच्यताम्। किमर्थं समग्रस्य एव समस्तपदस्य तत्र सर्वनामसंज्ञा वक्तव्या? एवं खलु। कथयति, पदाङ्गाधिकारे तस्य दन्तस्य इति परिभाषया परमसर्वस्मै इत्यादिषु सिद्धेः, इत्यादिषु तत्र एतेषां कार्याणां, नाम तदेव स्मै इत्यादि आदेशाः ये सर्वनामसंज्ञां निमित्तीकृत्य प्रवर्तन्ते, तेषां सिद्धिर्जायते एव खलु। अतः किमर्थं वृथा तदन्तस्य संज्ञा वक्तव्या? एवं किल। तस्य अन्ते यः वर्तते तस्य एव तत्र
सर्वनामसंज्ञा वक्तव्या। अन्ते यः सर्वादिगणपठितः शब्दः श्रूयमाणः वर्तते। एवञ्च वर्णाश्रमे तर इत्यत्रापि अन्त्यस्य एव सर्वनामसंज्ञां यदि कथयामः तर्हि तस्य एव सर्वनामसंज्ञायाः प्राप्तिः तत्र दर्शनीया। द्वन्द्वे च इत्यनेन वक्तव्यं द्वन्द्वस्य अन्ते विद्यमानस्य सर्वनामसंज्ञा न भवति, अन्यत्र तु भवति। अथ द्वन्द्वे च इत्यादयः निषेधः अपि सप्रयोजनकाः भविष्यन्ति। तर्हि तदन्तस्य एषा संज्ञा वक्तव्या इति कुतः? अर्थात् परमसर्व इत्यादिषु परम इति विशेषणम् अपि समस्तपदे यत् समासे यत् श्रूयमाणं वर्तते तत् परमिति विशेषणमपि सर्वनामसंज्ञाकोटौ निवेशनीयम् इति कुतः? अपेक्षितानि लभ्यमानानि खलु सन्ति। अपेक्षितानां रूपाणां सिद्धिः जायमाना एव खलु वर्तते। अतः तदन्तस्य नाम सर्वशब्दः यस्य अन्ते वर्तते तावतः समग्रस्यापि तदन्तस्य समुदायस्य सर्वनामसंज्ञा वक्तव्या इति न खलु भवेत् इति तत्र उच्यते। एवं किल? तर्हि उच्यते इत्यत आह तथा नास्ति भोः। अत्र अन्यदपि नाम तदन्तस्य सर्वनामसंज्ञायाः प्रतिपादने अन्यानि प्रयोजनानि कानिचन विशिष्टानि सन्ति। तानि प्रयोजनानि अपि अस्माभिः अत्र ज्ञेयानि। एवं किल? कथयति तेनेति। एतावान् पक्षः अत्र सम्यक् अवगन्तव्यः, ततः एव समाधानम् अपि अवगम्स्यते। समीचीनम्। यतः अग्रे सूक्ष्माः विचाराः वर्तन्ते मूले। मूलसम्बद्धाः तु विचारणीयाः एव, ततः परम् उद्ग्रन्थाः विचाराः सामान्येन अवलोकयिष्यन्ते। एवं किल? अस्तु। तर्हि समाधानं किमाह? तेनेति। मूले पश्यन्तु पङ्क्तिं। तेन अर्थात् कथयति तदन्तस्यापि संज्ञा बलेन इत्यर्थः। नाम परमसर्व इत्यादिषु उत्तरपदत्वेन विद्यमानः सर्वशब्दः इत्यस्य एव न, परन्तु सर्वशब्दः यस्य अन्ते वर्तते। परमसर्व इति शब्दस्य अन्ते वर्तते। अतः तदन्तस्य अर्थात् परमशब्दस्य परमसर्वशब्दस्य सर्वस्यापि तदन्तसंज्ञा बलेन नाम तदन्तस्यापि सर्वनामसंज्ञायाः स्वीकारेण अथवा तदन्तस्यापि सर्वनामसंज्ञायाः स्वीकारबलेन। एवं खलु? अग्रे पश्यन्तु मूले किमुक्तं? परमसर्वत्र इति त्रल् परमभवकान् इत्यत्र कच्च सिद्ध्यति। अत्र च नाम परमसर्वत्र परमभवकान् इत्यत्र अकच् च सिद्ध्यति। अकच् प्रत्ययः तत्र सिद्धो भवति इति। एवं खलु? तर्हि इदानीं रूपसिद्धिः अत्र उभयोः अपि अस्माभिः ज्ञातव्या वर्तते। आदौ परमसर्वत्र इत्यस्य रूपसिद्धिं कुर्मः। तत्र तद्धितेषु सूत्रं श्रूयते सप्तम्यास्त्रल् इति। तेन किमुच्यते? तेन उच्यते किं सर्वनाम बहुभ्यः अर्थात् किं शब्दात् सर्वनामशब्दात् बहुशब्दात् च सप्तम्यन्तेभ्यः नाम कीदृशात्? सप्तम्यन्तात् सर्वनामशब्दः सः सप्तम्यन्तः स्यात्। सप्तम्यन्तेभ्यः त्रल् प्रत्ययः भवति इत्युच्यते। अयं सूत्रार्थः सम्यक् बुद्धौ स्थापनीयः। ततः सिद्धान्ते अवगमनं पूर्णतया भविष्यति। अस्तु, तर्हि
परमसर्व, परमश्चासौ सर्वश्च परमसर्व इति शब्दः साध्यते। एवं खलु? परमसर्व इति शब्दात् साक्षात् त्रल् प्रत्ययो न भवति, सप्तम्यन्तात् त्रल् प्रत्ययः भवति। परमसर्वस्मिन् इत्यस्मिन् अर्थे त्रल् इति प्रत्ययः भवति इत्यर्थः। तदर्थं त्रल् प्रत्ययः तद्धितप्रत्ययः। एवं खलु? तद्धितेषु एकः सिद्धान्तः। तद्धितप्रत्ययाः सुबन्तादेव भवन्ति। तत्र सुबन्तादेव प्रत्ययानां विधाने सन्ति प्रयोजनानि, तानि वयम् अग्रे पठिष्यामः। तद्धितप्रकरणे विस्तरेण पठिष्यामः। सम्यक्। अत्र सप्तम्यन्तात् त्रल् भविष्यति, तर्हि त्रल् तावता भवितुं नार्हति यावता तत्र सप्तमी विभक्तिः नोपपद्येत। अपि च सूत्रेण किमुच्यते? सप्तम्यास्त्रल् नाम सर्वनाम संज्ञकात्, कीदृशात्? सप्तम्यन्तात्। यद्यपि तत्र अन्यशब्दद्वयमपि परिगणितं, किम्? अपि च बहु। तयोः गणने भिन्नं प्रयोजनं, तत् अग्रे एव द्रक्ष्यामः। सद्यः सप्तम्यास्त्रल् इत्यस्य प्रकृते भवन्तः सूत्रार्थम् अवगच्छन्तु। सर्वनामशब्देभ्यः, कीदृशेभ्यः? सप्तम्यन्तेभ्यः त्रल् प्रत्ययो भवति। सर्वस्मिन् इत्यस्मिन् अर्थे सर्व इत्यस्मात् सर्वज्ञि इति सप्तम्यन्तात् त्रल् भवति। तदनन्तरं कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा भवति। सुपोधातुप्रातिपदिकयोः इत्यनेन सुपः लुक् भवति। सुप् तत्र ङि इति भवति, तस्य लुक् भवति। सर्वत्र त्रलन्तानाम् अव्ययत्वं भवति। एवमेव परमसर्वत्र इत्यत्रापि परमश्चासौ सर्वश्च परमसर्वः तस्मिन् परमसर्वस्मिन्, ततः सप्तम्यन्तात् परमसर्व ङि त्रल् भवति। सम्यक्। इदानीं यदि तु प्रकृते, नाम मुख्यः विषयः अस्माभिः कः चर्चनीयः वर्तते? यदि तु प्रकृते केवलस्य सर्वशब्दस्य एव सर्वनामसंज्ञा उच्येत। एवं खलु? तदा त्रल् प्रत्ययः न सम्भवेत्। कथं? कुतः इति चेत् त्रल् प्रत्ययः सप्तम्यन्ताद् विहितः। एवं खलु? प्रकृते च सप्तमी सर्वशब्दात् नोत्पन्ना वर्तते। अवधानं कर्तव्यम्। प्रकृते सप्तमी परमसर्वशब्दाद् विहिता वर्तते। एवं खलु? केवलात् सर्वशब्दात् सप्तमी नोत्पन्ना वर्तते। अतः प्रकृते त्रल् प्रत्ययं कर्तुं न शक्नुमः यावता परमसर्वशब्दात् सप्तम्याः स्वीकारः न स्यात्। अतः परमसर्वशब्दात् प्रकृते सप्तमी उत्पन्ना वर्तते। एवं खलु? अतः प्रकृते त्रल् प्रत्ययः तदा एव विधातुं शक्यः यदा परमसर्व इत्यस्य समग्रस्यापि सर्वनामसंज्ञा भविष्यति, वा न वा? सा च संज्ञा तदन्तस्यापि इयं संज्ञा भवति इति सिद्धान्तस्वीकारे एव लप्स्यते। एवं खलु? अतः तत्र त्रल् प्रत्ययस्य विधानं
तद्धितप्रत्ययस्य विधानं भवतु, तदन्तात् भवतु इति एतदर्थं तदन्तस्य ग्रहणं प्रकृते स्वीक्रियते क्रियते इति। एवमेव अन्यदुदाहरणम् अकचः सिद्धिः अपि भवति यदा तदन्तस्य ग्रहणं क्रियते इत्युच्यते। एवं खलु? तदर्थं पूर्वमपि यद्यपि तत् सूत्रम् अस्माभिः श्रुतं वर्तते, व्याख्यादिषु चर्चितं वर्तते, अधुना पुनः स्मर्यते। किम्? अव्ययसर्वनाम्नामकच् प्राक्टेः इति। एवं खलु? कः अर्थः? अव्ययानां सर्वनाम्नां च अकच् प्रत्ययः भवति टेः प्राक् इत्युच्यते। अयमपि तद्धितप्रत्ययः एव इति अवधानं कर्तव्यम्। एवं खलु? यद्यपि शब्दानन्तरं न भवति, परन्तु शब्दात् पूर्वमेव भवति, शब्दस्य मध्ये एव आगत्य भवति अयमकच्। आदौ उदाहरणं साधयामः, ततः परं पश्यामः, ततः परं व्याख्यानमपि द्रक्ष्यामः। किमस्ति उदाहरणं? परमभवकान् इति। भवद्भिः भवान् इति रूपं तु श्रुतं स्यात्, प्रसिद्धं। भवति, भवत्, तत्र कः शब्दः? मूलशब्दः भवत् शब्दः। ततोपि वस्तुतः मूलतः कः शब्दः? भवतु इति शब्दः। तकारान्तः सः, परन्तु तत्र उकारः इति संज्ञकः श्रूयते। युष्मदस्मद् भवतु किं? भवतु इति शब्दः सर्वादिगणे पठितः वर्तते। तत्र उकारः अनुबन्धः योजितः वर्तते, तस्य भिन्नं प्रयोजनम्। उकारानुबन्धयोजनस्य भिन्नं प्रयोजनं तद् अग्रे ज्ञास्यते। भवतु इत्यस्य भवति इति अवशिष्यते, सर्वनामसंज्ञा अस्ति। सम्यक्। पुल्लिङ्गे प्रथमाविभक्तेः एकवचने किं रूपं भवति? भवान् इति। तत्र भवति इति शब्दः सर्वनामसंज्ञकः इति कृत्वा प्रथमाविभक्तेः एकवचने भवान् इति रूपं भवति इत्युक्तं खलु? परन्तु अकचः पक्षे अव्ययसर्वनाम्नामकच प्राक्टेः इत्यनेन मूलशब्दः कः सम्पन्नः भवति चेत् भवतक्। एवं खलु? पश्यन्तु, भवत् इति शब्दः, तत्र टिभागः कः? अत्। तस्मात् पूर्वम् अकच् भवति। एवं खलु? अकचः अक् इति अवशिष्यते। कः? अक् इति। तर्हि पृथक् पृथक् कृत्वा लिखेम टिप्पणीपुस्तिकायां। किं नाम टिभागं पृथक् कुर्मः, ततः पूर्वम् अवशिष्टं भागं च पृथक् लिखामः। कथं लिखामः? भव अत्, अत् इति खलु अचोन्त्यादिटिः इत्यनेन टिभागः अस्ति। भव अत्, अनयोः मध्ये आगत्य अक् स्थास्यति। नाम अत् इत्यतः पूर्वम् अक् स्थास्यति इति सूत्रमेव कथयति। किम्? अव्ययसर्वनाम्नामकच प्राक्टेः। अतः भव अक् अत् भवकत्। एवं खलु? भवकत् इति मूलशब्दः सिद्धः। मया भवतक् इति उक्तं खलु पूर्वं, तद् अशुद्धं। भवकत्, भव अक् अत् भवकत्। एवं खलु? इति अकचसहितः शब्दः, मूलशब्दः सिद्धः। वस्तुतः भवति इत्येव मूलशब्दः, परन्तु अकचसहितः भवकत् इति सिद्धः इति भवति। अयम् अकच् स्वार्थे, कुत्सिते, अज्ञातादिषु अर्थेषु भवति इति अग्रे पठिष्यते तद्धितेषु। अयम् अकच्। सम्यक्। तर्हि किं? कः शब्दः? भवकत्। भव अक् अत् भवकत् इति मूलशब्दः सिद्धः। अस्य मूलभवकत् इति शब्दस्य
पुंलिङ्गे प्रथमाविभक्तेः एकवचने भवकान् इति रूपं भवति। यथा भवच्छब्दस्य भवान् इति रूपं भवति, तद्वद् अस्यापि भवकत् इति शब्दस्य भवकान् इति रूपं भवति। एवं खलु। तत्र तदन्तम् अधुना स्वीकुर्मः। परमश्चासौ भवकच्च परमभवकान् इति। एवं खलु वा न वा? तर्हि प्रकृते परमभवत् इतो नाम अकचः अपि प्राक् कः शब्दः अत्र तदन्तः परमभवत्। एवं खलु? कः शब्दः? परमभवत्। इदानीं प्रकृते अकच यः अस्ति सः अपि तद्धितप्रत्ययः एव अस्ति इति स्मर्तव्यम्। एवं खलु? तद्धितप्रत्ययश्च तावता प्रवृत्तिं नार्हति यावता सुबन्तम् अस्माभिः न स्वीक्रियते। सुबन्तादेव तद्धितोत्पत्तिः। प्रकृतिसुबन्तात् प्रकृतिसुबन्ते यः टिभागः तस्मात् टेः पूर्वम् आगत्य अकच भविष्यति इति अत्र स्मर्तव्यं। यद्यपि सुप् यः आगच्छति तस्य लोपः भवति, सुपो धातु प्रातिपदिकयोः। सुब्लोपात् परं यः तत्र यच्छब्दस्वरूपम् अवशिष्टं भवति, एवं खलु? तत्र यः टिभागः तस्मात् पूर्वम् आगत्य तत्र अकच् तिष्ठति, सोऽपि प्रत्ययः एव, परन्तु तस्य स्थितिः साक्षात् प्रातिपदिकात् परतः न भवति, सुबन्तात् परतः न भवति, परन्तु यस्य उक्तः तस्य टेः पूर्वमेव भवति। परन्तु अवधानं किं कर्तव्यम् इति चेत् टेः प्राक् अकच भवति इत्येकम्। अपरं च मुख्यम् अवधानं सुबन्तत्वम् आदौ परमभवत् इति शब्दस्य सम्पादनीयं भविष्यति, ततः परमेव अयम् अकच भविष्यति। कुतः? यतः अयमपि तद्धितप्रत्ययः। एवं खलु? तर्हि इदानीं सुबन्तत्वं यदि पश्यन्तु, यथा अस्माभिः परमसर्वत्र इति चिन्तितं तद्वत् अत्र भवति। भेदः एषः, परमसर्वत्र परतः विहितः, अयं तु टेः पूर्वं विधीयते। कः? अकच्। उभयत्रापि सुबन्तत्वम् अपेक्षितं, तत् स्मर्तव्यं। तर्हि परमश्चासौ तत्र परमश्चासौ भवांश्च परमभवत् इति साधयामः। परमभवान् इति भवति, तत्र मूलशब्दः परमभवत्। परमभवत् इत्यत्र अज्ञातार्थे वा कुत्सितार्थे वा तत्र अज्ञाताद्यर्थेषु तत्र अयम् अकच् विधीयते। तदर्थम् एतेन सुबन्तेन भाव्यं। केन? परमभवत् शब्देन। अस्य विग्रहस्तु कुत्सितः परमभवान् इति लौकिकविग्रहः कर्तव्यः स्यात्। अलौकिकविग्रहे तु तत्र परमभव सु विशेषणविग्रहस्तु तद्धिते ज्ञास्यते, नाम सुबन्तत्वं कथञ्चित् अस्य स्वीकार्यं प्रकृते। ततः अकच्। एवं खलु? ततः तद्धिते क्षन्तव्यः। कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा, प्रातिपदिकसंज्ञानन्तरं सुबोधातुप्रातिपदिकयोः इत्यनेन तत्र आगतस्य सुपः लुक् भवति। अपि च सुबन्तादेव तद्धितोत्पत्तिः अथवा प्रकृतिसुबन्तस्य एव तद्धितोत्पत्तिः अकचः
तथा सिद्धान्तः कुतः तत्तु तद्धितेषु ज्ञास्यते इति उक्तं। तावत् पर्यन्तं भवद्भिः प्रतीक्षणीयं किं यत् तद्धितानां विषये सिद्धान्तः वर्तते यत् सुबन्तादेव तद्धितोत्पत्तिः स्यात्। यदि तथा नो चेत् तर्हि अनिष्टान्तराणि उत्पन्नानि भवन्ति, तानि तु तद्धितेषु एव ज्ञास्यन्ते। सम्यक् तावता इदमेव बुद्धौ स्थापनीयं यत् सुबन्तादेव तद्धितोत्पत्तिः भवति। सम्यक् अस्तु। अत्र विचारः प्रचलन् वर्तते, न समाप्तः। परमभवकान् इति आदाय पुनः विचारं वयं करिष्यामः, ततः व्याख्याने प्रवेक्ष्यामः, ततः अग्रिमां विचाराणामपि स्पष्टतां कुर्मः। अद्यतनपाठस्तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्य अस्माकं क्रमे 27 पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।